अथ श्री पिप्पलादकृत शनिस्तोत्रम्। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः। प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रूरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रूरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रूरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल। स्वप्ने तस्मै निजं राज्यं सौमे शौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जन्मे चकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल। स्वप्ने तस्मै निजं राज्यं सौमे शौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जन्मे चकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल। स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमे चकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमे चकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमे चकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे शौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जन्मे चकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे शौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जन्मे चकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ। तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे शौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने। यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च। नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च। यः पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निजं राज्यं सौमे सौरिः प्रसीदतु। केशनीलाञ्जनप्रख्यं मनश्चेष्टाप्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्जनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ते तद्व शुद्धबुद्धिप्रदायिने यैभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः प्रीयतां मे ग्रहोत्तमः। नमोऽस्तु कोणसंस्थाय पिङ्गलाय नमोऽस्तु ते। नमस्ते बभ्रुरूपाय कृष्णाय च नमोऽस्तु ते। नमस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसंज्ञाय नमस्ते शौरये विभो। नमस्ते मन्दसंज्ञाय शनैश्चर नमोऽस्तु ते। प्रसादं कुरु देवेश दीनस्य प्रणतस्य च।